अन्यथा नास्ति इति वाचिकस्य अर्थः। राज्ञः जातावेवेति जातौ एव इति वाच्यम्। राज्ञः जातौ एव इति वाच्यम् इति। अनन्तरं पुनः अग्रे भी एकं सूत्रमस्ति मिलित्वा अर्थः उदाहरणम् अग्रे वदति। ये च अभावकर्मणोः इति सूत्र। अत्र अन् इति अनुवर्तते तत्र नस्तद्धिते इति सूत्रात् नस्तद्धिते इति अनुवर्तते। प्रकृत्या इति अनुवर्तते। अन् इति सूत्रम् अनुवर्तते। अन् अन् इति सूत्रमस्ति। अन् इति सूत्रस्य अनुवृत्ति प्रकृत्यैकाच् इति सूत्रमस्ति। प्रकृत्यैकाच् तस्मात् प्रकृत्या इति अनुवर्तते। नस्तद्धिते इति सूत्रात् तद्धिते इति अनुवर्तते। एवं सूत्रार्थः भवति यादौ तद्धिते परे अर्थात् यकारेण आरम्भः भवति तादृश तद्धित प्रत्ययः। यादौ तद्धिते परे अन् प्रकृत्या स्यात्। अन्नन्तशब्दस्य यदा राजन् राजन् इति अन्नन्तशब्दः तर्हि तस्य अन् किं भवति प्रकृत्या स्यात्। नस्तद्धिते इति लोपः न भवति। सामान्यतः नस्तद्धिते इति लोपः भवितुम् अर्हति। तस्य लोपस्य निषेधः क्रियते। अन् प्रकृत्या स्यात् न तु भावकर्मणोः। हा यत्र भावार्थे वा कर्मार्थे प्रत्ययाः भवन्ति तत्र तु न भवति एतत्। तत्र अयं विषयः नास्ति। भावार्थे कर्मार्थे अयं विषयः नास्ति। सामान्यतः अपत्यार्थे भवति। तदेव उक्तं यादौ तद्धिते परे अन् प्रकृत्या स्यात् न तु भावकर्मणोः इति। तत्र भावकर्मण विषये तथा न भवति इति उक्तं। तस्य वयम् अनन्तरं पश्यामः। भावकर्मार्थे यदा भवति राज्ञः भवः इति तत्र भिन्नं भिन्नं रूपं भवति। तस्य अग्रे पुनः अस्ति राज्ञः कर्म वा राज्ञः भावः वा राज्यम् इति अस्ति। तद्भिन्नं रूपं तद् वयम् अग्रे पठामः। अग्रे अस्ति अग्रिमपङ्क्ति। इदानीं वयं राजन् शब्दस्य अपत्यम् इति पश्यामः। राज्ञः अपत्यम् राजन्यः। राज्ञः अपत्यम् राजन्यः कथं भवति प्रक्रिया राजन् शब्दः तस्मात् पूर्वोक्तार्थे जात्यर्थे किं भवति यत् प्रत्ययः भवति। यत् प्रत्ययस्य तकारस्य लोपः तर्हि यकारः राजन्य इति भवति। तत्र नस्तद्धिते इति टी लोपः भवितुम् अर्हति। नस्तद्धिते इति टेः लोपः भवितुम् अर्हति। राज्ञः क्षत्रियायां जातम् अपत्यं पुमान् इत्यर्थः। राज्ञः क्षत्रियायां जातम् अपत्यं पुमान् इति अर्थः। राज्ञः क्षत्रियायां जातम् अपत्यं पुमान् इत्यर्थे अस्ति। तर्हि राजन् तत्र अन् अन् इत्यस्य टेः नस्तद्धिते इति सूत्रेण तत्र लोपः भवितुम् अर्हति। परन्तु अनेन सूत्रेण तस्य निषेधः क्रियते। ये चाभावकर्मणोः इति सूत्रेण प्रकृतिभावः विधीयते। तत्र प्रकृतिभावः अर्थात् यथा पूर्वं तिष्ठति। राजन् इति अस्ति राजन् इत्येव तिष्ठति यदा पूर्वं भवति। तर्हि राजन् य राजन्य इति तत्र तत्र उक्तमस्ति। क्षत्रियात् क्षत्रियायां स्वभार्यायाम् उत्पन्नः राजन्यः इति
धर्मशास्त्रेषु प्रसिद्धम् इति मनोरमा। पश्यतु या किं भवति, क्षत्रियात् क्षत्रियायां स्वभार्यायां उत्पन्नः राजन्यः इति धर्मशास्त्रेषु प्रसिद्धः। यत् प्रत्यये प्रकृतिभावात् न टिलोपः। यदा शूद्रादौ इति, तत्र किमर्थं शूद्रादौ उत्पन्नः चेत् राजनः भवति। यदा उदाहरणं पश्यतु, तत्र क्षत्रियात् शूद्रायां वा तदन्यस्यां वा अनूढायाम् उत्पन्नः। पिता क्षत्रियः, स्त्री, तस्य पत्नी शूद्रा, अथवा तस्य पत्नी नास्ति, कापि अन्या अनूढा, तत्र जातः, तर्हि राजन इति भवति। राजन इति भवति शब्दः, राज अण्प्रत्ययान्तः भवति, राजन। राजनः इति भवति। तत्रापि टिलोपः भवितुमर्हति, राजन् अ इत्यत्रापि टिलोपः भवितुमर्हति। तत्रापि एवमस्ति, अन् इति अग्रे एकं सूत्रमस्ति, अन् अन् इति सूत्रेण पश्यतु, अणि अन् प्रकृत्या स्यात्। अग्रिमं सूत्रम् अन् इति सूत्रम्, अणि अण् प्रत्यये परे अन् प्रकृत्या स्यात्। तेन किं भवति, तत्रापि टिलोपः न, तत्रापि टिलोपः न, तर्हि राजन् अ, राजन् अ। तत्र पश्यतु, पुनरेकवारं पश्यतु, राजन्य इत्युक्ते क्षत्रियात् क्षत्रियायां स्वभार्यायाम् उत्पन्नः राजन्यः। यदि क्षत्रियात् क्षत्रियात् यदि शूद्रायां वा तदन्यस्यां वा अनूढायां वा उत्पन्नः राजन्, राजन अण्, तत्रापि नस्तद्यते इति सूत्रेण टिलोपः भवितुमर्हति, टिलोपे प्राप्ते अन् इति सूत्रम्। तत्र इनण्यनपत्ये इति सूत्रात् अण् इति अनुवर्तते, अणि इति अनुवर्तते, इनण्यनपत्ये इति सूत्रं, तस्मात् सूत्रात् अणि इति अनुवर्तते। प्रत्येकाच् इति सूत्रात् प्रकृत्या इति, प्रकृत्येकाच् इति सूत्रात् प्रकृत्या इति अनुवर्तते। तर्हि सूत्रार्थः भवति किम्, अण् इत्यस्य सूत्रार्थः किं भवति, अणि अन् प्रकृत्या स्यात्, अणि अन् प्रकृत्या स्यात् इति टिलोपो न। तर्हि राजन् प्लस् अण् नकारस्य संज्ञालोपः, आदिवृद्धिः तु समानं, राजन् अ नस्तद्धिते इति टिलोपे प्राप्ते अन् इति सूत्रेण प्रकृतिभावः विधीयते। तर्हि प्रकृतिभावे सति राजन इति रूपं भवति। तस्मात् प्रातिपदिकं संज्ञा प्रत्ययरूपे विसर्गे तत्र राजनः इति सूत्रे ये च अभावकर्मणोः इति सूत्रे, अभावकर्मणोः इति दलस्य किं प्रयोजनम् इति प्रश्नः। किमर्थं सूत्रे अभावकर्मणोः? उत्तरमुक्तं, तत्र यत्र राज्ञः कर्म, यत्र राज्ञः भावः वा भवतु, तत्र यत् प्रत्ययः न भवति, न तत्र एतद् प्रकृतिभावः न भवति इति दर्शयितुं तत्र एवमस्ति। अर्थात् पश्यतु, तत्र राज्यमिति तदेव अणि इति, गुणवचन ब्राह्मणादिभ्यः इति शञ्ञ प्रत्ययः भवति, टिलोपः भवति, तर्हि राज्यम् इति रूपं भवति। तत्र किं का राजन् शब्दः, राज्ञः कर्म, राज्ञः भावः इति अर्थे राजन् शब्दात् गुणवचन ब्राह्मणादिभ्यः इति सूत्रेण किं प्रत्ययः, प्रत्ययः शञ्ञ। तर्हि राजन् य, राजन् य, अत्र भावकर्मणोः इति अभावकर्मणोः इति सूत्रे उक्तमिति कृत्वा यत्र भावकर्मविषयः भवति तत्र तु टिलोपः भवति।
तिरोभावः कुत्र न भवति यत्र भावार्थः वा कर्मार्थः नास्ति भावकर्मार्थः नास्ति तत्र तिलोभावः न प्रकृतिभावः भवति अत्र तिलोभावः भवति तिलोभावः भवति इति कृत्वा अत्र किं रूपं भवति राज इति भवति राजन अस्ति तिलोपे राज या राज्य राज राज या राज्य प्रातिपदिकं तस्मात् नपुंसकलिंगे प्रथमा एकवचने राज्यम् अनन्तरं संयोगादिभ्यश्च संयोगादिश्च इति सूत्रम् संयोगादिश्च इन् इन् इति अनुवर्तते तत्र इनण्यनपत्ये इति सूत्रात् इनण्यनपत्ये इति सूत्रात् इन् अनुवर्तते अणि इति च अनुवर्तते प्रकृत्यैकाच् इति सूत्रात् प्रकृत्या इति अनुवर्तते इत्युक्ते अण्परे संयोग आदि इन् संयोगादि इनः किं न भवति प्रकृतिभावः स्यात् इन् प्रकृत्या स्यात् अणिपरे संयोगादि इन् इति योजनीयं संयोगादि इन्न प्रकृत्या स्यात् अणिपरे अण्प्रत्यये परे चक्रिणः अपत्यं चाक्रिणः चक्रिणः अपत्यं चाक्रिणः चक्रिन् इति शब्दः चक्रिन् चक्रिन् इति शब्दः चक्रिन् इति कोऽपि तस्याः नाम चक्री इति कस्य कोऽपि अस्ति चक्री तस्य पुत्रः अपत्यं किं भवति चाक्रिणः तर्हि कथं भवति मूलशब्दः अस्ति चक्रिन् तर्हि तत्र इन् अस्ति अन्ते इन् अस्ति चक्रिन् इति शब्दे अन्ते इन् अस्ति इन् इत्यस्य पूर्वं संयोगः अस्ति क्र कृ संयोगः अस्ति कृ न अलोरन्तर संयोगः कृ इति संयोगः तर्हि संयोगादि अस्ति इन् इन् संयोगादि अस्ति इन् संयोगादि अस्ति चेत् तस्य इनः किं भवति अण् प्रत्यये परे अण् प्रत्ययः परे अस्ति अण् प्रत्ययः अपि परे अस्ति तर्हि किं भवति तस्य इनः लोपः न भवति लोपः न भवति अत्र तर्हि चक्रिन् आ अण् आ चक्रिण चक्रिण पश्यतु चक्रिणः अपत्यम् अभिवृद्धि चाक्रिण पश्यतु चक्रिणः अपत्यं चाक्रिणः इति चक्रिणः अपत्यं चाक्रिणः इति अभिवृद्धिः भवति पुनः अग्रे न मपूर्वो अपत्ये अवर्मणः इति सूत्रम् न मपूर्वोपत्ये वर्मणः इति सूत्रम् न मपूर्वोपत्ये वर्मणः मपूर्वः अपत्ये अवर्मणः इति पदच्छेदः न मपूर्वः अपत्ये अवर्मणः इति पदच्छेदः
पश्यामः तत्र अन इति अनुवर्तते, अणि इति अनुवर्तते, प्रकृत्या इति अनुवर्तते, भस्य अंगस्य मपूर्वो अन्न प्रकृत्या न स्यात् अपत्ये अणि। अत्र एवम् अस्ति मपूर्वः अन्न, अन्ते अन्न भवति परन्तु तस्य अनः पूर्वं किं भवेत्? मा मपूर्वः अन्न भवति चेत् तस्य किं न भवति? प्रकृत्या न स्यात्, तस्य प्रकृतिभावः न भवति, प्रकृत्या न स्यात्, प्रकृत्या न स्यात् कदा? अपत्ये अणि, अपत्यार्थक अण् प्रत्यये परे। मपूर्वः अन्न प्रकृत्या न स्यात् अपत्ये अणि। मपूर्वः अन्न प्रकृत्या न स्यात् अपत्ये अणि। अर्थः स्पष्टः, यत्र अन् भवति तत्र मपूर्वत्वं न स्यात्। मपूर्वः अन् प्रकृत्या न स्यात्, तत्र लोपः भवति इत्यर्थः। पश्यतु तत्र उदाहरणं भाद्रसामः इति उदाहरणं। भाद्रसामः भद्रसाम्नः अपत्यम्, भद्रसाम्नः अपत्यम् इति विग्रहः। तत्र पश्यतु अणि अण् प्रत्यये परे टिलोपः भवति, अण् प्रत्यये परे तत्र टिलोपः भवति। तस्य टिलोपः अनः मपूर्वत्वात् न प्रकृतिभावः, तत्र प्रकृतिभावं भवितुम् अर्हति पूर्वसूत्रेण, तत्र प्रकृतिभावविधायकं सूत्रमस्ति खलु, तेन सूत्रेण किं भवितुम् अर्हति? एचाभावकर्मणोः इति सूत्रेण सूत्रेण तत्र प्रकृतिभाव अट्टेः निषेधः भवितुम् अर्हति, परन्तु अत्र किम् उक्तं? मपूर्व इति एकः नियमः कृतः तत्र, मपूर्वत्वात् अत्र किं न भवति? तत्र प्रकृतिभावः न भवति, प्रकृतिभावः न भवति, टिलोपः भवति। प्रकृतिभावः न भवति चेत् टिलोपः भवति, तर्हि किं भवति? किं भवति? भद्रसामन् इति शब्दः, भद्रसामन् भद्रसाम्नः अपत्यम्, भद्रसामन् अण्, भद्रसामन् अण् मपूर्वक न मपूर्वक अन् अस्ति इति कृत्वा टिलोपः भवति, तर्हि भद्रसाम अ, भद्रसाम अ आदिवृद्धि, भाद्रसाम अ, भाद्रसाम इति रूपं भवति, भाद्रसाम। भाद्रसाम इति प्रातिपदिकं, प्रथम एकवचने भाद्रसामः इति रूपं, भाद्रसामः, भाद्रसाम आ भाद्रसाम। अग्रिमं मपूर्वः इति सूत्रे किमर्थम्? मपूर्वः इति किमर्थम्? तस्य उत्तरम् उक्तं, यत्र मपूर्वत्वं नास्ति तत्र तु अनः प्रकृतिभावः न भवेत्, प्रकृतिभावः भवेत्, तदर्थं सूत्रे अन् इति, मपूर्वः इति। यत्र मपूर्वत्वं नास्ति तत्र किं भवति? प्रकृतिभावनिषेधः नास्ति, तत्र प्रकृतिभावः भवति, तदर्थमेव मपूर्वः इति उक्तं। तत्र सौत्वनः इति, सौत्वनः, पश्यतु तत्र मपूर्वत्वं नास्ति, सुत्वनो अपत्यम् इति अस्ति। पश्यतु सुत्वनः अपत्यम् इति विग्रहः,
सुत्वनः अपत्यम् तत्र मपूर्वत्वाभावात् प्रकृतिभावः तत्र मपूर्वत्वं नास्ति मपूर्वत्वं नास्ति इति तत्र टिलोपः नास्ति टिलोपः नास्ति चेत् सुत्वन् इति शब्दः आदिवृद्धि सौत्वन् सुत्वन् आदिवृद्धि सौत्वन् आ सौत्वन सौत्वनः इति शब्दः भवति सौत्वनः अपत्यार्थे इति किमर्थम् इति सूत्रे अपत्ये इति उक्तम् अपत्ये इति किमर्थम् तर्हि यत्र अपत्यार्थः नास्ति तत्र तु प्रकृतिभावनिषेधः नास्ति यदा पश्यतु चर्मणा परिवृतः इत्यर्थे चर्मणा परिवृतः रथः कोऽपि रथः तत्र परिवृतः अस्ति किं चर्मणा परिवृतः अस्ति तर्हि चार्मणः रथः इति प्रयोगः चार्मणः रथः तत्र अपूर्वत्वमस्ति तथापि प्रकृतिभावनिषेधः नास्ति किमर्थं तत्र अपत्यार्थः नास्ति तत्र परिवृतः अर्थे भवति परिवृत इत्यर्थे चर्मन् शब्दात् परिवृतार्थे अण् प्रत्ययः चर्मन् शब्दात् तस्मिन् अर्थे चर्मन् चर्मसे ठकाव चर्मणः ततः चर्मन् शब्दात् अण् प्रत्ययः भवति परिवृतो रथः इति सूत्रमस्ति परिवृतो रथः अग्रे पठामः वयं परिवृतो रथः इति सूत्रेण अण् तत्र अपत्यर्थः नास्ति परिवृतो रथः इति सूत्रेण अण् प्रत्ययः तत्र अपत्यर्थः नास्ति तेन कारणेन तत्र किं नास्ति प्रकृति तत्र प्रकृति प्रकृतिलो प्रकृतिभावस्य निषेधः नास्ति तर्हि तत्र चार्मणः इति भवति चार्मणः चार्मन् चर्मन् अ चर्मन् अ चार्मन् अ आदिवृत्ति नकारस्य णत्वं चार्मणः इति भवति अवर्मणः इति किमर्थमस्ति वर्मन् इति शब्दत्रापि वर्मन् इति यत्र भवति तत्रापि अयं नियमः नास्ति तदर्थं तद् दर्शयितुमेव अवर्मणः इति सूत्रे उक्तं तत्र पश्यतु चक्रवर्मन् इति कश्चन चक्रवर्मन् चक्रवर्मन् चक्रवर्मणः अपत्यं चक्रवर्मणः तत्र वर्मन् इति शब्दः अस्ति वर्मणः इति शब्दः अस्ति तेन कारणेन तत्रापि प्रकृतिभावनिषेधः न चक्रवर्मणे अस्ति खलु ई चक्रवर्मणः इति अस्ति सूत्रम् चक्रवर्मन् इति कश्चन चक्रवर्मन् इति कश्चन वैयाकरणः अस्ति तस्य सूत्रमस्ति तस्य नाम्ना पाणिनिना कृतम् ई चक्रवर्मणस्य इति सूत्रमस्ति द्रष्टुं शक्यते ई चक्रवर्मन् चक्रवर्मणः अपत्यं तर्हि वर्मशब्दः अस्ति इति कृत्वा वर्मन् शब्दः अस्ति इति कृत्वा तत्रापि प्रकृतिभावनिषेधः नास्ति इदानीं समयः जातः तथापि एकं वार्तिकमपि तद् अस्ति तेन सह तदपि उक्त्वा वयं समापयामः वा हितनाम्न इति वाच्यम् वा हितनाम्न इति वाच्यम् हितनाम्नः विकल्पेन किं भवति विकल्पेन अन् इत्यस्य टिलो टेः लोपः भवति हितनाम्नः हितनामन् इति शब्दः न मपूर्व इति प्रतिषेत इति शेषः अर्थात् न मपूर्वः इति प्रतिषेधः हितनाम्न शब्दस्य विकल्पेन भवति इत्यर्थः न मपूर्वः इति प्रतिषेधः हितनाम्नः वा स्यात् हितनाम्नः वा स्यात् इति वाच्यम् अर्थात् तत्र टि लोपे अपि रूपं भवति टिलोपाभावेपि रूपं भवति अन्नित्यस्य लोपे अपि रूपं भवति अन्नित्यस्य लोपाभावेपि रूपं भवति तत्र पश्यतु हितनामन् इति कश्चन कस्यचित् नाम अस्ति हितनामन्
हितनाम्नः अपत्यम्, हितनामन हितनाम्नः अपत्यम्, अण् प्रत्ययः हितनामन आ तत्र वा हितनाम्न इति वाच्यम् इति वार्तिकेन विकल्पेन तेः लोपे हितनाम अ विकल्पेन ति लोपः तर्हि हितनाम अ आदिवृद्धि हैतनाम अ हैतनाम इति प्रातिपदिकं सुप्रत्यय ऋत्वे विसर्गे हैतनामः इति लुक् टिलोपवक्षे टिलोपाभावे हैतनामन हितनामन अ आदिवृद्धि हैतनामन अ हैतनामन हैतनामन सुप्रत्यय ऋत्वे विसर्गे हैतनामनः एवं हैतनामः इत्यपि रूपमस्ति हैतनामनः इत्यपि रूपमस्ति इति इति रूपद्वयम् रूपद्वयमस्ति तत्र इति इति अद्य एतावत् पर्यन्तम् अद्य इति शब्दः।